राजोवाच स्वायम्भुवस्येह मनोर्वंशोऽयं विस्तराच्छ्रुतः यत्र विश्वसृजां सर्गो मनूनन्यान् वदस्वनः यत्र धर्मा हि विविधाश्चतुर्वर्णाश्रिताः शुभाः मन्वन्तरे हरेर्जन्म कर्माणि च महीयसः गृह्णन्ति कवयो ब्रह्मन्तानि नो वद शृण्वताम् यदस्मिन्नन्तरे ब्रह्मन् भगवान् विश्वभावनः कृतवान् कुरुते कर्ता ह्यतीतेनागतेऽथवा। ऋषिरुवाच मनवोऽस्मिन् व्यतीताः षट्कल्पे स्वायम्भुवादयः आद्यस्ते कथितो ह्यत्र देवादीनां च सम्भवः आकूत्यान् देवहूत्यान् च दुहित्रोस्तस्य वै मनोः धर्मज्ञानोपदेशार्थं भगवान् पुत्रतां गतः कृतं पुरा भगवतः कपिलस्यानुवर्णितम् आख्यास्ये भगवान् यज्ञो यच्चकार कुरुद्वः विरक्तः कामभोगेषु शतरूपापतिः प्रभुः विसृज्य राज्यं तपसे सभार्यो वनमाविशत् सुनन्दायां वर्षशतं पदैकेन भुवं स्पृशन् तप्यमानस्तपो घोरमिदमन्वाह भारत। मनुरुवाच येनायन्तपते विश्वं विश्ववीर्यं यतस्तपः यो जागर्ति शयानेऽस्मिन्नायन्तं वेद वेदसः आत्मा वास्यमिदं विश्वं यज्जगत्यां जगन्मनः तेन त्यक्तेन भुञ्जीथा मा गृधः कस्यचिद्धनम् यन्न पश्यन्ति पश्यन्तं चक्षुर्यस्य नरिष्यति तं भूतनिलयं देवं सुपर्णमुपधावत यस्याद्यन्तौ न मध्यं च न परो नान्तरं बहिः विश्वस्यामूनि यद्यस्माद्विश्वं च तद्ऋतं महत् स विश्वकायः पुरुहूत ईशः सत्यं परं ज्योतिरजः पुराणः धत्तेस्य जन्माद्यजयात्मशक्त्या तां विद्ययोदस्य निरीहास्ते अथाग्रऋषयः कर्माणि हन्ते कर्म हन्तवे ईहमानो हि पुरुषः प्रायो नीहां प्रपद्यते ईहते भगवानीशो न हि तत्र विषज्यते आत्मलाभेन पूर्णार्थो नावसीदन्ति ये नुतम् तमीहमानन्निरहङ्कृतं बुधैर्निराशिषं पूर्णमनन्यचोदितम् तच्छिक्षयन्तन्निजवर्त्ममूढान् प्रभुं प्रपद्येऽखिलधर्मभावनम्। श्रीशुक उवाच इति मन्त्रोपनिषदं व्याहरन्तं समाहितं दृष्ट्वा सुरा यातुधाना जग्धुमभ्यद्रवन् क्षुधा तांस्तथा वसितान् वीक्ष्य यज्ञः सर्वगतो हरिः यामैः परिवृतो देवैर्हत्वा शासत्रिविष्टपम् स्वारोचिषो द्वितीयस्तु मनुरग्नेः सुतोऽभवत् द्युमत्सुषेण रोचिष्मत्प्रमुखास्तस्य चात्मजाः तत्रेन्द्रो रोचनस्त्वासीद्देवाश्च तुषितादयः ऊर्जस्तम्भादयः सप्त ऋषयो ब्रह्मवादिनः ऋषेस्तु वेदशिरसस्तुषितानामपत्न्यभूत् तस्याञ्जज्ञे ततो देवो विभुरित्यभिविश्रुतः अष्टाशीतिसहस्राणि मुनयो ये धृतव्रताः अन्वशिक्षन् व्रतं तस्य कौमारब्रह्मचारिणः तृतीय उत्तमो नाम प्रियव्रतसुतो मनुः पवनसृञ्जयो यज्ञहोत्राद्यास्तत्सुता नृप वसिष्ठतनयाः सप्त ऋषयः प्रमदादयः सत्यावेदश्रुता भद्रा देवा इन्द्रस्तु सत्यजित् धर्मस्य सूनृतायान्तु भगवान् पुरुषोत्तमः सत्यसेन इति ख्यातो जातः सत्यव्रतैः सह सोनृतव्रतदुःशीलानसतो यक्षराक्षसान् भूतद्रुहो भूतगणांस्त्ववधीत् सत्यजित्स्तुतः चतुर्थ उत्तमभ्राता मनुर्नाम्ना च तापसः
वृषः ख्यातिर्नरः केतुरित्याद्या दशतत्सुताः सत्यका हरयो वीरा देवास्त्रिशिख ईश्वरः ज्योतिर्धामादयः सप्त ऋषयस्तापसेन्तरे देवा वैधृतयो नाम विधृते स्तनया नृप नष्टाः कालेन यैर्वेदा विधृताः स्वेन तेजसा तत्रापि जज्ञे भगवान् हरिण्यां हरिमेधसः हरिरित्याहुतो येन गजेन्द्रो मोचितो ग्रहात् राजोवाच बादरायण एतत्ते श्रोतुमिच्छामहे वयम् हरिर्यथा गजपतिङ्ग्राहग्रस्तममुमुचत् तत्कथासु महत्पुण्यं धन्यं स्वस्त्ययनं शुभम् यत्र यत्रोत्तमश्लोको भगवान् गीयते हरिः सूत उवाच परीक्षितैवं स तु बादरायणिः प्रायोपविष्टेन कथासु चोदितः उवाच विप्राः प्रतिनन्द्य पार्थिवं मुदा मुनीनां सदसि स्म शृण्वताम् श्रीशुक उवाच आसीद्गिरिवरो राजं स्त्रिकूट इति विश्रुतः क्षीरोदेनावृतः श्रीमान् योजनायुतमुच्छ्रितः तावता विस्तृतः पर्यक्त्रिभिः शुरुङ्गैः पयोनिधिम् दिशश्च रोचयन्नास्ते रौप्याय सहिरण्मयैः अन्यैश्च ककुभः सर्वा रत्नधातुविचित्रितैः नानाद्रुमलतागुल्मैः निर्घोषैर्निर्झराम्भसाम् सदा निर्णिज्यमानाङ्घ्रिः समन्तात्पयोर्मिभिः करोति श्यामलां भूमिं शुभैर्मरकतादिभिः सिद्धचारणगन्धर्वविद्याधरमहोरगैः किन्नरैरप्सरोभिश्च क्रीडद्भिर्जुष्टकन्दरः यत्र सङ्गीतसन्नादैर्नदद्गुहममर्षया अभिगर्जन्ति हरयश्लाघिनः परशङ्कया नानारण्यपशुव्रातसङ्कुलद्रोण्यलङ्कृतः चित्रद्रुमसुरोद्यानकलकण्ठविहङ्गमः सरित्सरोभिरच्छोदैः पुलिनैर्मणिवालुकैः देवस्त्रीमज्जनामोदसौरभाक्तानिलैर्युतः तस्य द्रोण्यां भगवतो वरुणस्य महात्मनः उद्यानमृतुमन्नाम आक्रीडं सुरयोषिताम् सर्वतोऽलङ्कृतं दिव्यैर्नित्यपुष्पफलद्रुमैः मन्दारैः पारिजातैश्च पाटलाशोकचम्पकैः च्यूतैः प्रियालैः पनसैराम्रैराम्रातकैरपि क्रमुकैर्नारिकेलैश्च खर्जूरैर्बीजपूरकैः मधुकैः सालतालैश्च तमालैरसनार्जुनैः अरिष्टोदुम्बरप्लक्षैर्वटैः किं शुकचन्दनैः पिचुमन्दैः कोविदारैः सरलैः सुरदारुभिः द्राक्षेक्षुरम्भाजम्बूभिर्बदर्यक्षाभयामलैः बिल्वैस्कपित्थैर्जम्बीरैर्वृतो भल्लातकादिभिः तस्मिन् सरस्सु विपुलं लसत्काञ्चनपङ्कजम् कुमुदोत्पलकल्हारशतपत्रश्रियोर्जितम् मत्तषट्पदनिर्जुष्टं शकुन्तैः कलनिस्वनैः हंसकारण्डवाकीर्णं चक्राह्वैः सारसैरपि जलकुक्कुटको यष्टिदात्यूहकुलकूजितम् मत्स्यकच्छपसञ्चारचलत्पद्मरजः पयः कदम्बवेतसनलनीपवञ्जुलकैर्वृतम् कुन्दैः कुरबकाशोकैः शिरीषैः कुटजेङ्गुदैः कुब्जकैः स्वर्णयूथीभिर्नागपुन्नागजातिभिः मल्लिकाशतपत्रैश्च माधवीजालकादिभिः शोभितन्तीरजैश्चान्यैर्नित्यर्तुभिरलन्द्रुमैः तत्रैकदा तद्गिरिकाननाश्रयः करेणुभिर्वारणयूथपश्चरन् सकण्टकं कीचकवेणुवेत्रवद्विशालगुल्मं प्ररुजन् वनस्पतीन् यद्गन्धमात्राद्धरयो गजेन्द्राव्याघ्रादयो व्यालमृगाः सखड्गाः
महोरगाश्च पिभयाद्रवन्ति सगौरकृष्णाः शरभाश्च मर्यः वृकावराहा महिषर्क्षशल्या गोपुच्छसाला वृकमर्कटाश्च अन्ये च क्षुद्रा हरिणाः शशादयश्चरन्त्यभीता यदनुग्रहेण सघर्मतप्तः करिभिः करेणुभिर्वृतो मदच्युत्कलभैरनुद्रुतः गिरिङ्गरिम्णा परितः प्रकम्पयन्निषेव्यमाणो लिकुलैर्मदाशनैः सरोनिलं पङ्कजरेणुरूषितं जिघ्रन्विदूरात् मदविह्वलेक्षणः वृतस्वयूथेन तृषार्दितेन तत्सरोवराभ्याशमथागमद्रुतम् विगाह्य तस्मिन्नमृताम्बुनिर्मलं हेमारविन्दोत्पलरेणुवासितम् पपौनिकामन्निजपुष्करोद्धृतं स्वात्मानमद्भिस्नपयन् गतक्लमः स्वपुष्करेणोद्धृतशीकराम्बुभिर्निपाययत् संस्नपयन् यथा गृही घूर्णन् करेणून्कलभांश्च दुर्मदो नाचष्टकृच्छ्रं कृपणो जमायया तन्तत्र कश्चिन्नृपदैव चोदितो ग्राहो बलीयांश्चरणे रुषाग्रहीत् यदृच्छयैवं व्यसनं गतो गजो यथा बलं सोऽतिबलो विचक्रमे तथा तुरं यूथपतिं करेण वो विकृष्यमाणं तरसा बलीयसा विचुक्रुषुर्दीनधियो परे गजाः पार्ष्णिग्रहाः तारयितुं न चाशकन् नियुध्यतोरेवमिभेन्द्रनक्रयोर्विकर्षतोरन्तरतो बहिर्मिथः समाः सहस्रं व्यगमन्महीपते सप्राणयोश्चित्रममं सतामराः ततो गजेन्द्रस्य सहो बलौजसां कालेन दीर्घेण महानभूद्व्ययः विकृष्यमाणस्य जले वसीदतो विपर्ययो भूत्सकलञ्जलौकसः इत्थं गजेन्द्रस्य यदापसङ्कटं प्राणस्य देही विवशो यदृच्छया अपारयन्नात्मविमोक्षणे चिरं दध्याविमां बुद्धिमथाभ्यपद्यत नमामि मे ज्ञातय आतुरङ्गजाः कुतः करिण्यः प्रभवन्ति मोचितुम् ग्राहेण पाशेन विधातुरावृतोऽप्यहं च तं यामि परम्परायणम् यः कश्चनेशो बलिनोऽन्तकोरगात् प्रचण्डवेगादभिधावतो भृशम् भीतं प्रपन्नं परिपाति यद्भयान् मृत्युः प्रधावत्यरणन्तमीमहि श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनो हृदि जजाप परमञ्जाप्यं प्राग्जन्मन्यनुशिक्षितम् गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकम् पुरुषायादिबीजाय परेशाय हि धीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयं भुवम् यस्वात्मनीदं निजमाययार्पितं क्वचिद्विभातं क्व च तत्तिरोहितम् अविद्धदृक्साक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्स्नशो लोकेषु लीनेषु च सर्वहेतुषु तमस्तदासीद्गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोर्हति गन्तुमीरितम् यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकं व्रतमव्रणं वने सर्वात्मभूताः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाश्रयसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिताम् नमः कैवल्यनाथाय निर्वाणसुखसंविदे
नमः शान्ताय घोराय मूढाय गुणकर्मणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्ट्रे सर्वप्रत्ययहेतवे असत्याच्च विमुक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय नारायणायार्तिविनाशनाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदुष्मपाय तत्क्षोभविस्फूर्जितमानसाय युक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यन्धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किञ्चाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये ते भगवत्प्रधानाः अत्यद्भुतं यच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चरचराः नामरूपविभेदेन जल्प्या च कलया कृताः यथार्चिषोऽग्नेः सवितुर्गभस्तयो निर्यान्ति संयान्त्यसकृत्स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानिशरीरसर्गः स वै न देवासुरमर्त्यतिर्यन्न स्त्री न षण्ढो न पुमान्न जन्तुः नायं गुणः कर्म न सन्न चासन्निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किमन्तर्बहिश्चावृतये भयोऽन्या इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोकावरणस्य मोक्षणम् सोऽहं विश्वसृजं विश्वमविश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगीशं तन्नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेगशक्तित्रयायाखिलधीगुणाय प्रपन्नपालाय दुरन्तशक्तये बुद्धीन्द्रियाणामनवाप्यवर्त्मने नायं वेदस्वमात्मानं यच्छक्त्याहं धिया हतः तन्दुरत्ययमाहात्म्यं भगवन्तं नतोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानाः नैते यदोपससृपुर्निखिलात्मकत्वात् तत्राखिलामरवरो हरिराविरासीत् तन्तद्वदार्तमुपलभ्य जगन्निवासस्तोत्रं निशम्यति विजैः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधो ह्यगमदाशु यतो गजेन्द्रः सोऽन्तः सरस्युरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिं ख उपात्तचक्रम् उत्क्षिप्यसाम्बुजकरं गिरमाह कृच्छ्रान्नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडीतमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमोमुच दुःश्रियाणाम् श्रीशुक उवाच तदा देवर्षिगन्धर्वा ब्रह्मेशानपुरोगमाः मुमुचुः कुसुमासारं शंसन्तः कर्म तद्धरेः नेदुर्दुन्दुभयो दिव्या गन्धर्वाननृतुर्जगुः ऋषयश्चारणाः सिद्धास्तुष्टुवुः पुरुषोत्तमम् योऽसौ ग्राहः स वै सद्यः परमाश्चर्यरूपधृक् मुक्तो देवलशापेन हूहूर्गन्धर्वसत्तमः प्रणम्य शिरसाधीशम् उत्तमश्लोकमव्ययम् अगायत यशोधाम कीर्तन्यगुणसत्कथम्
सोऽनुकम्पित ईशेन परिक्रम्य प्रणम्यतम् लोकस्य पश्यतो लोकं स्वमगान्मुक्तकिल्बिषः गजेन्द्रो भगवत्स्पर्शाद्विमुक्तो ज्ञानबन्धनात् प्राप्तो भगवतो रूपं पीतवासाश्चतुर्भुजः स वै पूर्वमभूद्राजा पाण्ड्यो द्रविडसत्तमः इन्द्रद्युम्न इति ख्यातो विष्णुव्रतपरायणः स एकदाराधनकाल आत्मवान् गृहीतमौनव्रत ईश्वरं हरिं जटाधरस्तापस आप्लुतोच्युतं समर्चयामास कुलाचलाश्रयः यदृच्छया तत्र महायशा मुनिः समागमच्छिष्यगणैः परिश्रितः तं वीक्ष्य तूष्णीमकृतार्हणादिकं रहस्युपासीनमृषिश्चुकोपः तस्मा इमं शापमदादसाधुरयन् दुरात्मा कृतबुद्धिरद्य मध्येलनात्प्राविशतान्तमिस्रं यथा गजस्तब्धमतिः सदोषः श्रीशुक उवाच एवं शप्त्वा गतोऽगस्त्यो भगवान् नृपसानुगः इन्द्रद्युम्नोऽपि राजर्षिर्दिष्टं तदुपधारयन् आपन्नः कौञ्जरीं योनिम् आत्मस्मृतिविनाशिनीम् हर्यर्चनानुभावेन यद्गजत्वेऽप्यनुस्मृतिः एवं विमोक्ष्य गजयूथपमब्जनाभस्तेनापि पारिषदताङ्गमितेन युक्तः गन्धर्वसिद्धविबुधैरुपगीयमानकर्माद्भुतं स्वभवनं गरुडासनोगात् एवं महाराज तवेरितो मया कृष्णानुभावो गजराजमोक्षणम् स्वर्ग्यं यशस्यं कलिकल्मषापहं दुःस्वप्ननाशं कुरु वर्य शृण्वताम् अथानुकीर्तयन्त्येतच्छ्रेयस्कामाद्विजातयः शुचयः प्रातरुत्थाय दुःस्वप्नाद्युपशान्तये इदमाह हरिः प्रीतो गजेन्द्रं कुरु सत्तमा शृण्वतां सर्वभूतानां सर्वभूतमयो विभुः श्रीभगवानुवाच ये मां त्वाञ्च सरश्चेदं गिरिकन्दरकाननम् वेत्रकीचकवेणूनां गुल्मानि सुरपादपान् शृङ्गाणीमानि धिष्ण्यानि ब्रह्मणो मे शिवस्य च क्षीरोदं मे प्रियं धाम श्वेतद्वीपं च भास्वरम् श्रीवत्सं कौस्तुभं मालाङ्गदां कौमोदकीं मम सुदर्शनं पाञ्चजन्यं सुपर्णं पतगेश्वरम् शेषं च मत्कलां सूक्ष्मां श्रियं देवीं मदाश्रयाम् ब्रह्माणं नारदमृषिं भवं प्रह्लादमेव च मत्स्यकूर्मवराहाद्यैरवतारैः कृतानि मे कर्माण्यनन्तपुण्यानि सूर्यसोमहुताशनान् प्रणवं सत्यमव्यक्तं गोविप्रान् धर्ममक्षयम् दाक्षायणीं धर्मपत्नीं सोमकश्यपयोरपि गंगां सरस्वतीं नन्दां कालिन्दीं सितवारणम् ध्रुवं ब्रह्मऋषीन् सप्तपुण्यश्लोकांश्च मानवान् उत्थायापररात्रान्ते प्रयताः सुसमाहिताः स्मरन्ति मम रूपाणि मुच्यन्ते ते महसोऽखिलात् ये मां स्तुवन्त्यनेनाङ्गप्रतिबुध्यनिशात्यये तेषां प्राणात्यये चाहं ददामि विमलां मतिम् श्रीशुक उवाच इत्यादिश्य हृषीकेशः प्राध्माय जलजोत्तमम् हर्षयन् विबुधानीकमारुरोह खगाधिपम् श्रीशुक उवाच राजन्नुदितमेतत्ते हरेः कर्माघनाशनम् गजेन्द्रमोक्षणं पुण्यं रैवतन्त्वन्तरं शृणु पञ्चमो रैवतो नाम मनुस्तापससोदरः बलविन्ध्यादयस्तस्य सुता अर्जुनपूर्वकाः विभुरिन्द्रः सुरगणा राजन् भूतरयादयः हिरण्यरोमा वेदशिरा ऊर्ध्वबाह्वादयो द्विजाः पत्नी विकुण्ठा शुभ्रस्य वैकुण्ठैः सुरसत्तमैः
तयोः स्वकलया जज्ञे वैकुण्ठो भगवान् स्वयं। वैकुण्ठः कल्पितो येन लोको लोकनमस्कृतः। रमया प्रार्थ्यमानेन देव्या तत्प्रियकाम्यया। तस्यानुभावः कथितो गुणाश्च परमोदयाः। भौमान् रेणून् स विममे यो विष्णोर्वर्णयेद्गुणान्। षष्ठश्च चक्षुषः पुत्रश्चाक्षुषो नाम वै मनुः। पुरुः पुरुषसुद्युम्नप्रमुखाश्चाक्षुषात्मजाः। इन्द्रो मन्द्रद्युमस्तत्र देवा आप्यादयो गणाः। मुनयस्तत्र वैराजहरिमद्वीरकादयः। तत्रापि देवः सम्भूत्यां वैराजस्याभवत्सुतः। अजितो नाम भगवानंशेन जगतः पतिः। पयोब्धिं येन निर्मथ्यसुराणां साधिता सुधा। भ्रममाणोऽम्भसि धृतः कूर्मरूपेण मन्दरः। राजोवाच यथा भगवता ब्रह्मन्मथितः क्षीरसागरः। यदर्थं वा यतश्चाद्रिन्दधाराम्बुचरात्मना। यथामृतं सुरैः प्राप्तं किमन्यदभवत्ततः। एतद्भगवतः कर्म वदस्व परमाद्भुतम्। त्वयेत्थं कथ्यमानेन महिन्ना सात्वतां पतेः। नातितृप्यति मे चित्तं सुचिरन्तापतापितम्। सूत उवाच सम्पृष्टो भगवानेवन्द्वैपायनसुतो द्विजाः। अभिनन्द्य हरेर्वीर्यमभ्याचष्टुं प्रचक्रमे। श्रीशुक उवाच यदा युद्धे सुरैर्देवा बाध्यमानाः शितायुधैः। गतासवो निपतितानोत्तिष्ठेरन् स्म भूयशः। यदा दुर्वासशापेन सेन्द्रालोकास्त्रयो नृप। निःश्रीकाश्चाभवंस्तत्र नेषुरिज्यादिकाः क्रियाः। निशाम्यैतत्सुरगणा महेन्द्रवरुणादयः। नाध्यगच्छन् स्वयं मन्त्रैर्मन्त्रयन्तो विनिश्चयम्। ततो ब्रह्मसभान् जग्मुर्मेरोर्मूर्धनि सर्वशः। सर्वं विज्ञापयाञ्चक्रुः प्रणताः परमेष्ठिने। सविलोक्येन्द्रवाय्वादीन् निःसत्त्वान् विगतप्रभान्। लोकानमङ्गलप्रायान् सुरांश्चैव यथा विभुः। समाहितेन मनसा संस्मरन् पुरुषं परम्। उवाचोत्फुल्लवदनो देवान् स भगवान् परः। अहं भवो यूयमथोऽसुरादयो मनुष्यतिर्यग्द्रुमघर्मजादयः। यस्यावतारां शकला विसर्जिता व्रजाम सर्वे शरणं तमव्ययम्। न यस्य वध्यो न च रक्षणीयो नोपेक्षणीयादरणीयपक्षः। तथापि सर्गस्थितिसंयमार्थं धत्ते रजः सत्त्वतमांसि काले। अयं तु तस्य स्थितिपालनक्षणः सत्त्वञ्जुषाणस्य भवाय देहिनाम्। तस्माद्व्रजामः शरणं जगद्गुरुं स्वानां सनो धास्यति शंसुरप्रियः। श्रीशुक उवाच इत्याभाष्यसुरान् वेधाः सह देवैररिन्दमा। अजितस्य पदं साक्षाज्जगामतमसः परम्। तत्रादृष्टस्वरूपाय श्रुतपूर्वाय चाभ्यधात्। स्तुतिमद्भुतदैवीभिर्गीर्भिस्त्ववहितेन्द्रियः। ब्रह्मोवाच अविक्रियं सत्यमनन्तमाद्यं गुहाशयन्निष्कलमप्रतर्क्यम्। मनोग्रयाणं वचसा निरुक्तं नमामहे देववरं वरेण्यम्। विपश्चितं प्राणमनोधियात्मनामर्थेन्द्रियाभासमनिद्रमव्रणम्। छायातपौ यत्र न गृध्रपक्षौ तमक्षरं खन्त्रियुगं व्रजामहे। अजस्य चक्रं त्वजयेर्यमाणं मनोमयं पञ्चदशारमाशु। त्रिनाभिविद्युद्बलमष्टनेमि यदक्षमाहुस्तमृतं प्रपद्ये। यदेकवर्णं तमसः परं सदलोकमव्यक्तमनन्तपारम्। आसाञ्चकारोपसुपर्णपत्रमुपासते योगरथेन धीराः।
न यस्य कश्चातिपिपर्तिमायां यया जनो मुह्यति वेदनार्थम् तन्निर्जितात्मात्मगुणं परेशं नमामि भूतेषु समञ्चरन्तम् इमे वयं यत्कृपयैव ते तु सत्त्वेन सृष्टा बहिरन्तरं विभो गतिन्न सूक्ष्मा मृषयश्च विद्महे कुतोऽसुराद्या इतरप्रधानाः पादौ महीयं स्वकृतैव यस्य चतुर्विधो यत्र हि भूतसर्गः स वै महापूरुष आत्मतन्त्रः प्रसीदतां ब्रह्ममहाविभूतिः अम्भस्तु यद्रेत उदारवीर्यं सिद्ध्यन्ति जीवञ्च्युतवर्धमानाः लोकास्त्रयोथाखिललोकपालाः प्रसीदतां ब्रह्ममहाविभूतिः सोमं मनो यस्य समामनन्ति दिवौकसां वै बलमन्ध आयुः ईशो नगानां प्रजनः प्रजानां प्रसीदतान्नः स महाविभूतिः अग्निर्मुखं यस्य तु जातवेदा जातः क्रियाकाण्डनिमित्तजन्मा अन्तः समुद्रे पचतः स्वधातून् प्रसीदतान्नः स महाविभूतिः यच्चक्षुरासीत्तरणिर्देवयानन्त्रयीमयो ब्रह्मण एष धिष्ण्यम् द्वारं च मुक्तेरमृतस्य मृत्योः प्रसीदतान्नः स महाविभूतिः प्राणादभूद्यश्च चराचराणां प्राणः सहो वै बलमोजश्च वायुः अन्वास्मसम्राजमिवानुगावयं प्रसीदतान्नः स महाविभूतिः श्रोत्राद्दिशो यस्य हृदश्च खानि प्रजग्निरेखं पुरुषस्य नाभ्याः प्राणेन्द्रियात्मा स्वशरीरबन्धुः प्रसीदतान्नः स महाविभूतिः बलान्महेन्द्रस्त्रिदशाः प्रसादान्मन्योर्गिरीशो शरणाद्विरिञ्चः खेभ्यश्च छन्दांसिषयस्तु मेढ्रतः प्रसीदतान्नः स महाविभूतिः श्रीर्वक्षसः पितरश्छायया सन्धर्मस्तनादितरः पृष्ठतोऽभूत् द्यौर्यस्य शीर्ष्णोऽप्सरसो विहारात् प्रसीदतान्नः स महाविभूतिः विप्रो मुखाद् ब्रह्म च यस्य गुह्यं राजन्यासीद्भुजयोर्बलं च ऊर्वोर्विडोजोङ्घ्रिरवेदशूद्रौ प्रसीदतान्नः स महाविभूतिः लोभोधरात् प्रीतिरुपर्यभूद्युतिर्नस्तः पशव्यं स्पर्शेन कामः भ्रुवोर्यमः पक्ष्मभवस्तु कालः प्रसीदतान्नः स महाविभूतिः द्रव्यं वयः कर्मगुणाश्च शेषं यद्योगमाया विहताः पतन्ति यद्दुर्विभाव्यं प्रबुधावबोधं प्रसीदतान्नः स महाविभूतिः नमोऽस्तु तस्मा उपशान्तशक्तये स्वाराज्यलाभपरिपूरितात्मने गुणेषु मायारचितेषु वृत्तिभिर्न सज्जमानाय नमः स्वभूतये सत्त्वन्नो दर्शयात्मानमस्मत्करणगोचरः प्रपन्नानां दिदृक्षूणां सस्मितन्ते मुखाम्बुजम् तैस्तैस्वेच्छाकृतैरूपैः काले काले स्वयं विभो कर्म दुर्विषहं यन्नो भगवान् वै करोति हि क्लेशभूर्यल्पसाराणि कर्माणि विफलानि च देहिनां विषयार्तानां न तथैवार्पितं त्वयि नाधमः कर्मकल्पोऽपि विफलायेश्वरार्पितः कल्पते पुरुषस्यैव सह्यात्मा दयितो हितः यथा हि स्कन्धशाखानान्तरोर्मूलावसेचनम् एवमाराधनं विष्णोः सर्वेषामात्मनश्च हि नमस्तुभ्यमनन्ताय दुर्वितर्क्यात्मकर्मणे निर्गुणाय गुणेशाय सत्त्वस्थाय च साम्प्रतम् श्रीशुक उवाच एवं स्तुतः सुरगणैर्भगवान् हरिरीश्वरः तेषामाविरभूद्राजन् सहस्रार्कोदयद्युतिः तेनैव महसा सर्वे देवाः प्रतिहते क्षणाः नापश्यन् खन्दिशः क्षोणीमात्मानं चाग्रतो विभुम् विरिञ्चो भगवान् दृष्ट्वा सह शर्वेण भारत स्वच्छं मरकतः श्यामं कञ्जगर्भारुणे क्षणम् तप्तहेमावदातेन लसत्कौशेयवाससा
प्रसन्नचारु सर्वाङ्गं सुमुखं सुन्दरभ्रुवम् महामणिकिरीटेन केयूराभ्यां च भूषितम् कर्णाभरणनिर्भातकपोलश्रीमुखाम्बुजम् काञ्चीकलापवलयहारनूपुरशोभितम् कौस्तुभाभरणं लक्ष्मबिभ्रतं वनमालिनम् सुदर्शनादिभिः स्वास्त्रैर्मूर्तिमद्भिरुपासितम् तुष्टावदेव प्रवरः सर्वेशं पुरुषं परम् सर्वागरगणैः सार्धं सर्वाङ्गैरवनिङ्गतैः ब्रह्मोवाच अजाय जन्मस्थितिसंयमाय गुणाय निर्वाणसुखार्णवाय अणोरणिम्ने परिगण्यधाम्ने महानुभावाय नमो नमस्ते रूपं तवैतत्पुरुषर्षभेड्यं श्रेयोऽर्थिभिर्वैदिकतान्त्रिकैश्च योगेन धातः सहनस्त्रिलोकान् पश्याम्यमुष्मिन् भव विश्वमूर्ते त्वय्यग्र आसीदिदमात्मतन्त्रे त्वमादिरन्तो जगतोऽस्य मध्यम् घटस्य मृत्स्नेव परः परस्मात् त्वमेव चाशेषविशेषनामा त्वं माययात्माश्रयया स्वयेदन्निर्माय विश्वं तदनुप्रविष्टः पश्यन्ति युक्ता मनसा मनीषिणो गुणव्यवायेऽप्यगुणं विपश्चितः यथाग्निमेधस्य मृतं च गोषु भुव्यन्नम्बूत्खनने तथोर्व्याः योगैर्मनुष्या अधियन्ति हित्वा गुणेषु बुद्ध्या कवयो वयन्ति तन्त्वा वयन्नाथ समुज्जिहानं सरोजना भाति चिरेप्सितार्थम् दृष्ट्वा गता निर्वृतिमद्य सर्वे गजादवार्ता इव गाङ्गमम्भः सत्वं विधत्स्वाखिललोकपाला वयं यदर्थास्तव पादमूलम् समागतास्ते बहिरन्तरात्मन् किं वाद्य विज्ञाप्यमशेषसाक्षिणः अहङ्गिरित्रश्च सुरादयो ये दक्षादयोऽग्नेरिव केतवस्ते किं वा विधेमेष पृथग्विभाविता विधत्स्वशन्नो द्विजदेवमित्र श्रीशुक उवाच एवं विरिञ्च्यादिभिरीडितस्तद्विज्ञाय तेषां हृदयं यथैव जगादजीमूतगभीरया गिरा बद्धाञ्जलीन् संवृतसर्वकामान् एक एवेश्वरस्तस्मिन् सुरकार्ये सुरेश्वरः विहर्तुकामस्तानाः समुद्रोन्मथनादिभिः श्रीभगवानुवाच हन्त ब्रह्मन्नहो शम्भो हे देवा मम भाषितम् शृणुतावहिताः सर्वे श्रेयो वस्याद्यथा पुरा यातु धानैश्च दैतेयैस्तावत्सन्धिर्विधीयताम् कालेनानुगृहीतैस्तैर्यावद्वो भव आत्मनः अरयोऽपि हि सन्धेयाः सति कार्यार्थगौरवे अहिमूषकवद्देवा ह्यर्थस्य पदवीङ्गतैः अमृतोत्पादने यत्नः क्रियतामविलम्बितम् यस्य पीतस्य वै जन्तुर्मृत्युग्रस्तोमरो भवेत् क्षिप्त्वा क्षीरोदधौ सर्वावीरुतृणलतौषधीः मन्थानं मन्दरं कृत्वा नेत्रं कृत्वा तु वासुकिम् सहायेन मया देवा निर्मथध्वमतन्द्रिताः क्लेशभाजो भविष्यन्ति दैत्या यूयं फलग्रहाः यूयं तदनुमोदध्वं यदिच्छन्त्यसुराः सुराः न संरम्भेण सिद्ध्यन्ति सर्वेऽर्थाः सान्त्वया यथा न भेतव्यं कालकूटाद्विषाज्जलधिसम्भवात् लोभः कार्यो नवो जातु रोषः कामस्तु वस्तुषु श्रीशुक उवाच इति देवान् समादिश्य भगवान् पुरुषोत्तमः तेषामन्तर्दधे राजन् स्वच्छन्दगतिरीश्वरः तस्मै भगवते नमस्कृत्य पितामहः भवश्च जग्मतु स्वं स्वं धाम चेयुर्बलिं सुराः दृष्ट्वा रीनथ सम्पन्नान् जातक्षोभान् स्वनायकान् न्यषेधद्दैत्यराडुच्चैः सन्धिविग्रहकालवित् ते वैरोचनिमासीनं गुप्तं चासुरयूथपैः
श्रिया परमया जुष्टञ्जिताशेषमुपागमन् महेन्द्रश्लक्ष्णया वाचा सान्त्वयित्वा महामतिः अभ्यभाषत तत्सर्वं शिक्षितं पुरुषोत्तमात् तदरोचत दैत्यस्य तत्रान्ये ये सुराधिपाः शम्बरोरिष्टनेमिश्च ये च त्रिपुरवासिनः ततो देवासुराः कृत्वा संविदं कृतसौहृदाः उद्यमं परमं चक्रुरमृतार्थे परन्तप ततस्ते मन्दरगिरिमञ्जसोत्पाट्य दुर्मदाः नदन्त उदधिन्निन्युः शक्ताः परिघबाहवः दूरभारोद्वहः श्रान्ताः शक्रवैरोचनादयः अपारयन्तस्तं वोढुं विवशा विजहुः पथि निपतन् स गिरिस्तावद्बहून् अमरदानवान् चूर्णयामास महता भारेण कनकाचलः तांस्तथा भग्नमनसो भग्नबाहूरुकन्धरान् विज्ञाय भगवांस्तत्र बभूव गरुडध्वजः गिरिपातविनिष्पिष्टान् विलोक्यामरदानवान् ईक्षया जीवयामास निर्जरान् निर्व्रणान् यथा गिरिञ्चारोप्य गरुडे हस्तेनैकेन लीलया आरुह्य प्रययावब्धिं सुरासुरगणैर्वृतः अवरोप्य गिरिं स्कन्धात् सुपर्णः पततां वरः ययौ जलान्त उत्सृज्य हरिणा स विसर्जितः श्रीशुक उवाच तेनागराजमामन्त्र्य फलभागेन वासुकिम् परिधाय गिरौ तस्मिन्नेत्रमब्धिं मुदान्विताः आरेभिरे सुरायत्ता अमृतार्थे कुरुद्वः हरिः पुरस्ताज्जगृहे पूर्वं देवास्ततो भवन् तन्नैच्छन् दैत्यपतयो महापुरुषचेष्टितम् न गृह्णीमो वयं पुच्छमहे रङ्गममङ्गलम् स्वाध्यायश्रुतसम्पन्नाः प्रख्याता जन्मकर्मभिः इति तूष्णीं स्थितान् दैत्यान् विलोक्य पुरुषोत्तमः स्मयमानो विसृज्याग्रं पुच्छन् जग्राह सामरः कृतस्थानविभागास्ते एवं कश्यपनन्दनाः ममन्थुः परमायत्ता अमृतार्थे पयोनिधिम् मध्यमानेर्णवे सोद्रिरनाधारोह्यपो विशत् ध्रियमाणोऽपि बलिभिर्गौरवात् पाण्डुनन्दन ते सुनिर्विण्णमनसः परिम्लानमुखश्रियः आसन् स्वपौरुषे नष्टे दैवेनातिबलीयसा विलोक्य विघ्नेशगतिं तदेश्वरो दुरन्तवीर्यो वितथाभिसन्धिः कृत्वा वपुः काच्छपमद्भुतं महत्प्रविश्यतोऽयं गिरिमुज्जहार तमुत्थितं वीक्ष्य कुलाचलं पुनः समुत्थिता निर्मथितुं सुरासुराः दधारपृष्ठेन स लक्षयोजनप्रस्तारिणा द्वीप इवापरो महान् सुरासुरेन्द्रैर्भुजवीर्यवेपितं परिभ्रमन्तं गिरिमङ्गपृष्ठतः बिभ्रत्तदावर्तनमादिकच्छपो मेनेऽङ्गकण्डूयनमप्रमेयः तथा सुरानाविशदासुरेण रूपेण तेषां बलवीर्यमीरयन् उद्दीपयन् देवगणाश्च विष्णुर्दैवेन नागेन्द्रमबोधरूपः उपर्यगेन्द्रं गिरिराडिवान्य आक्रम्य हस्तेन सहस्रबाहुः तस्थौ दिवि ब्रह्म भवेन्द्रमुख्यैरभिष्टुवद्भिः सुमनोभिवृष्टः उपर्यधश्चात्मनि गोत्रनेत्रयोः परेण ते प्राविशता समेधिताः ममन्थुरब्धिं तरसा मदोत्कटा महाद्रिणा क्षोभितनक्रचक्रम् अहीन्द्रसाहस्रकरालदिङ्मुखश्वासाग्निधूमाहतवर्चसोऽसुराः पौलोमकालेयबलील्वलादयो दवाग्निदग्धाः सरला इवाभवन् देवांश्च तच्छ्वासशिखाहतप्रभान् धूम्राम्बरस्रग्वरकञ्चुकाननान् समभ्यवर्षन् भगवद्वशा घनाववुः समुद्रोर्म्युपगूढवायवः मथ्यमानात्तथा सिन्धोर्देवासुरवरूथपैः
यदा सुधा न जायेत निर्ममन्थाजितः स्वयम् मेघश्यामः कनकपरिधिः कर्णविद्योतविद्युन्मूर्ध्निभ्राजद्विलुलितवनस्रग्धरो रक्तनेत्रः जैत्रैर्दोर्भिर्जगदभयदैर्दन्दशूकं गृहीत्वा मत्नन्मत्ना प्रतिगिरिरिवाशोभताथो धृताद्रिः निर्मथ्यमानादुदधेरभूद्विषं महोल्बणं हालहलाह्वमग्रतः सम्भ्रान्तमीनोन्मकराहि कच्छपोत्तिमिद्विपग्राहतिमिङ्गिलाकुलात् तदुग्रवेगं दिशि दिश्युपर्यधो विसर्पदुत्सर्पदसह्यवीर्यम् भीताः प्रजादुद्रुवुरङ्गसेश्वरा अरक्ष्यमाणाः शरणं सदाशिवम् विलोक्य तं देववरं त्रिलोक्या भवाय देव्याभियुतं मुनीनाम् आसीनमद्रावपवर्गहेतोस्तपोजुषाणं स्तुतिभिः प्रणेमुः प्रजा ऊचुः देवदेव महादेव भूतात्मन् भूतभावन त्राहि नः शरणापन्नान् त्रैलोक्यदहनाद्विषात् त्वमेकः सर्वजगत ईश्वरो बन्धमोक्षयोः तन्त्वामर्चन्ति कुशलाः प्रपन्नार्तिहरं गुरुम् गुणमय्या स्वशक्त्यास्य सर्गस्थित्यप्ययान् विभो धत्से यदा स्वदृग्भूमन् ब्रह्मविष्णुशिवाभिधाम् त्वं ब्रह्म परमं गुह्यं सदसद्भावभावनम् नानाशक्तिभिराभासस्त्वमात्मा जगदीश्वरः त्वं शब्दयो निर्जगदादिरात्मा प्राणेन्द्रियद्रव्यगुणस्वभावः कालः क्रतुः सत्यमृतं च धर्मस्त्वय्यक्षरं यत्त्रिवृदा मनन्ति अग्निर्मुखन्तेऽखिलदेवतात्मा क्षितिं विदुर्लोकभवाङ्घ्रिपङ्कजम् कालो गतिस्तेऽखिलदेवतात्मनो दिशश्च कर्णौ रसनञ्जलेशः नाभिर्नभस्ते श्वसनन्नभस्वान् सूर्यश्च चक्षूंषि जलं स्मरेतः परावरात्मा द्रुहिणस्तवात्मा सोमो मनोद्यौर्भगवञ्छिरस्ते कुक्षिः समुद्रा गिरयोस्थिसङ्घारो माणि सर्वौषधिवीरुधस्ते छन्दांसि साक्षात् तव सप्तधातवस्त्रयीमयात्मन् हृदयं स धर्मः मुखानि पञ्चोपनिषत्तवेशयैस्त्रिंशदष्टोत्तरमन्त्रवर्गः यत्तच्छिवाख्यं परमात्मतत्त्वं देव स्वयं ज्योतिरवस्थितिस्ते छाया त्वधर्मो मुडयैर्विसर्गो नेत्रत्रयं सत्त्वरजस्तमांसि साक्षान्मनुःशास्त्रकृतस्तवेक्षा छन्दोमयो देवर्षिः पुराणः न ते गिरित्राखिललोकपालविरिञ्च वैकुण्ठसुरेन्द्रगम्यम् ज्योतिः परं यत्र रजस्तमश्च सत्त्वन्न यद्ब्रह्मनिरस्तभेदम् कामाध्वरत्रिपुरकालहराद्यनेकभूतद्रुहः क्षपयतस्तुतयेन तत्ते यत्त्वन्तकाल इदमात्मकृतं स्वनेत्रवह्निः स्फुलिङ्गशिखया भसितं तवेश ये त्वात्मरामगुरुभिर्हृदि चिन्तिताङ्घ्रिद्वन्द्वं चरन्तमुमया तपसेऽभितप्तम् कथन्त उग्रवपुषन्निरतं श्मशाने ते भूतभूतिमविदस्तव हीनलज्जाः तत्तस्य ते सदसतोः परतः परस्य नाञ्जस्वरूपगमने प्रभवन्ति भूम्नः ब्रह्मादयः किमुत संस्तवने वयन्तु तत्सर्गसर्गविषया अपि भक्तिमात्रम् एतत्परं प्रपश्यामो न परन्ते महेश्वर मृडनाय हि लोकस्य व्यक्तिस्ते व्यक्तकर्मणः श्रीशुक उवाच तद्वीक्ष्य व्यसनन्तासां कृपया भृशपीडितः सर्वभूतसुहृद्देव इदमाह सतीं प्रियाम् शिव उवाच अहो बत भवान्येतत्प्रजानां पश्य वैशसम् क्षीरोदमथनोद्भूतात् कालकूटादुपस्थितम् आसां प्राणपरीप्सूनां विधेयमभयं हि मे एतावान् हि प्रभोरर्थो यद्दीनपरिपालनम् प्राणैस्वैः प्राणिनः पान्ति साधवः क्षणभङ्गुरैः बद्धवैरेषु भूतेषु मोहितेष्वात्ममायया
पुंसः कृपयतो भद्रे सर्वात्मा प्रीयते हरिः प्रीते हरौ भगवति प्रीयेऽहं सचराचरः तस्मादिदङ्गरं भुञ्जे प्रजानां स्वस्तिरस्तु मे। श्रीशुक उवाच एवमामन्त्र्य भगवान् भवानीं विश्वभावनः तद्विषं जग्धुमारेभे प्रभावज्ञान्वमोदत। ततः करतलीकृत्य व्यापिहालाहलं विषम् अभक्षयन्महादेवः कृपया भूतभावनः तस्यापि दर्शयामास स्ववीर्यं गलकल्मषः यच्चकारगले नीलं तच्च साधोर्विभूषणम्। तप्यन्ते लोकतापेन साधवः प्रायशो जनाः परमाराधनं तद्धि पुरुषस्याखिलात्मनः। निशाम्य कर्म तच्छम्भोर्देवदेवस्य मीढुषः प्रजा दाक्षायणी ब्रह्मा वैकुण्ठश्च शशंसिरे। प्रस्कन्नं पिबतः पाणेर्यत् किञ्चिज्जगृहुः स्म तत् वृश्चिका हि विषौषध्यो दन्दशूकाश्च ये परे। श्रीशुक उवाच पीते गरे वृषाङ्केण प्रीतास्ते मरदानवाः ममन्थुस्तरसा सिन्धुं हविर्धानी ततोऽभवत्। तामग्निहोत्री मृषयो जगृहुर्ब्रह्मवादिनः यज्ञस्य देवपानस्य मेध्याय हविषे नृप। तत उच्चैश्रवानामहयो भूच्चन्द्रपाण्डुरः तस्मिन् बलिस्पृहाञ्चक्रे नेन्द्र ईश्वरशिक्षया। तत ऐरावतो नाम वारणेन्द्रो विनिर्गतः दन्तैश्चतुर्भिः श्वेताद्रेर्हरन् भगवतो महम्। ततो भवत्पारिजातः सुरलोकविभूषणः पूरयत्यर्थिनो योऽर्थैः शश्वद्भुवि यथा भवान्। ततश्चाप्सरसो जाता निष्ककण्ठ्यः सुवाससः रमण्यस्वर्गिणां वल्गुगतिलीलावलोकनैः। ततश्चाविरभूत् साक्षात् श्रीरमा भगवत्प्रिया रञ्जयन्ती दिशः कान्त्या विद्युत्सौदामनी यथा। तस्याञ्चक्रुस्पृहां सर्वे ससुरासुरमानवाः रूपौदार्यवयो वर्णमहिमा क्षिप्तचेतसः। तस्याश्चासनमानिन्ये महेन्द्रो महदद्भुतम् मूर्तिमत्यः सरिच्छ्रेष्ठा हेमकुम्भैर्जलं शुची। अभिषेचनिका भूमिराहरत् सकलौषधीः गावः पञ्चपवित्राणि वसन्तो मधुमाधवम्। ऋषयः कल्पयाञ्चक्रुरभिषेकं यथाविधि जगुर्भद्राणि गन्धर्वा नार्यश्च नन्दृतुर्जगुः। मेघामृदङ्गपणवमुरजानकगोमुखान् व्यनादयन् शङ्खवेणुवीणातुमुलनिस्वनान्। ततोऽभिशिशिचुर्देवीं श्रियं पद्मकरां सतीम् दिगिभाः पूर्णकलशैः सूक्तवाकैर्द्विजेरितैः। समुद्रः पीतकौशेयवाससी समुपाहरत् वरुणस्रजं वैजयन्तीं मधुना मत्तषट्पदाम्। भूषणानि विचित्राणि विश्वकर्मा प्रजापतिः हारं सरस्वती पद्ममजो नागाश्च कुण्डले। ततः कृतस्वस्त्ययनोत्पलस्रजन्नदद्विरेफां परिगृह्य पाणिना चचालवक्त्रं सुकपोलकुण्डलं सव्रीडहासं दधती सुशोभनम्। स्तनद्वयं चातिकृशोदरी समन्निरन्तरं चन्दनकुङ्कुमोक्षितम्। ततस्ततो नूपुरवल्गुसिञ्जितैर्विसर्पती हेमलते वसा बभौ। विलोकयन्ती निरवद्यमात्मनः पदं ध्रुवं चाव्यभिचारि सद्गुणम्। गन्धर्वयक्षासुरसिद्धचारणत्रैविष्टपेयादिषु नान्वविन्दत। नूनं तपो यस्य न मन्युनिर्जयो ज्ञानं क्वचित्तच्च न सङ्गवर्जितम्। कश्चिन्महांस्तस्य न कामनिर्जयः स ईश्वरः किं परतो व्यपाश्रयः। धर्मः क्वचित्तस्य न भूतसौहृदं त्यागः क्वचित्तच्च न मुक्तिकारणम्।
वीर्यन्न पुंसोऽस्त्यजवेगनिष्कृतन्न हि द्वितीयो गुणसङ्गवर्जितः क्वचिच्चिरायुर्न हि शीलमङ्गलं क्वचित्तदप्यस्ति न वेद्यमायुषः यत्रोभयं कुत्र च सोऽप्यमङ्गलः सुमङ्गलः कश्चन काङ्क्षते हि माम्। श्रीशुक उवाच एवं विमृश्याव्यभिचारि सद्गुणं पदं निजैकाश्रयि सद्गुणाश्रयम् वव्रे वरं सर्वगुणैरपेक्षितं रमा मुकुन्दं निरपेक्षमीप्सितम् तस्यां सदेश उशतीन्नवकञ्जमालां माद्यन्मधुव्रतवरूथगिरोपघुष्टाम् तस्थौ निवीय निकटे तदुरस्वधाम सव्रीडः स विकसन्नयनेन भीता स्वस्यास्त्रियस्त्रिजगतो जनको जनन्या वक्षो निवासमकरोत्परमं विभूतेः श्रीस्वाः प्रजाः सकरुणेन निरीक्षणेन यत्र स्थितैधयतसाधिपतीं स्त्रिलोकान् शङ्खतूर्यमृदङ्गानां वादित्राणां पृथक् स्वनः देवानुगानां सस्त्रीणां नृत्यतां गायतामभूत् ब्रह्मरुद्राङ्गिरो मुख्याः सर्वे विश्वसृजो विभुम् ईडिरे वितथैर्मन्त्रैस्तल्लिङ्गैः पुष्पवर्षिणः श्रिया विलोकिता देवाः सप्रजापतयः प्रजाः शीलादिगुणसम्पन्ना लेभिरे निर्वृतिं पराम् निस्सत्त्वा लोलुपा राजन्निरुद्योगागतत्रपाः यदा चोपेक्षिता लक्ष्म्या बभूवुर्दैत्यदानवाः अथासीद्वारुणी देवी कन्या कमललोचना असुरा जगृहुस्तां वै हरेरनुमतेन ते अथो दधेर्मथ्यमानात् काश्यपैरमृतार्थिभिः उदतिष्ठन्महाराजपुरुषः परमाद्भुतः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणस्रग्वी सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः नीलकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतस्य पूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षाद्विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यात आयुर्वेददृगिज्यभाक् तमालोक्यासुराः सर्वे कलशं चामृताहृतम् लिप्सन्तः सर्ववस्तूनि कलशन्तरसा हरन् नीयमाने सुरैस्तस्मिन् कलशे मृतभाजने विषण्णमनसो देवा हरिं शरणमाययुः इति तद्दैन्यमालोक्य भगवान् भृत्यकामकृत् मा खिद्यतमिथोऽर्थं वः साधयिष्ये स्वमायया मिथः कलिरभूत्तेषां तदर्थे तर्षचेतसाम् अहं पूर्वन्न त्वमिति प्रभो देवाः स्वभागमर्हन्ति ये तुल्यायासहेतवः सत्रयाग इवैतस्मिन्नेष धर्मः सनातनः इति स्वान् प्रत्यषेधन् वै दैतेया जातमत्सराः दुर्बलाः प्रबलान् राजन् गृहीतकलशान् मुहुः एतस्मिन्नन्तरे विष्णुः सर्वोपायविदीश्वरः योषिद्रूपमनिर्देश्यन् दधार परमाद्भुतम् प्रेक्षणीयोत्पलश्यामं सर्वावयवसुन्दरम् समानकर्णाभरणं सुकपोलोन्नसाननम् नवयौवननिष्पन्दस्तनभारकृशोदरम् मुखामोदानुरक्तालिहुङ्कारोद्विग्नलोचनम् बिभ्रत्स्वकेशभारेण मालामुत्फुल्लमल्लिकाम् सुग्रीवकण्ठाभरणं सुभुजाङ्गदभूषितम् विरजाम्बरसंवीतं चित्रं वध्वीयशोभया काञ्च्या प्रविलसद्वल्गुस्फुरच्चरणनूपुरम् सव्रीडस्मितविक्षिप्तभ्रूविलासावलोकनैः दैत्ययूथपचेतः सुकाममुद्दीपयन्मुहुः तेऽन्योन्यतः सुधापात्रं हरन्तस्त्यक्तसौहृदाः
क्षिपन्तो दस्युधर्मेण आयान्तीन् ददृशु स्त्रियम् अहो रूपमहो धाम अहो अस्यानवं वयः इति ते तामभिद्रुत्य पप्रच्छुर्जातः हृच्छयाः का त्वं कञ्जपलाशाक्षि कुतो वा किञ्चिकीर्षसि कस्यासि वदवामोरुमत्थन्तीव मनांसि नः न वयं त्वामरैर्दैत्यैः सिद्धगन्धर्वचारणैः स्पृष्टपूर्वान् तु जानीमो लोकेशैश्च कुतो नृभिः नूनं त्वं विधिना शुभ्रुप्रेषितासि शरीरिणाम् सर्वेन्द्रियमनःप्रीतिं विधातुं सघृणेन किम् सा त्वन्न स्पर्धमानानामेकवस्तुनि भामिनी ज्ञातीनां बद्धवैराणां संविधत्स्व सुमध्यमे वयं कश्यपदायादाभ्रातरः कृतपौरुषाः विभजस्व यथा न्यायन्नैव भेदो यथा भवेत्। श्रीशुक उवाच इत्युपामन्त्रितो दैत्यैर्मायायोषिद्वपुर्हरिः प्रहस्य रुचिरापाङ्गैर्निरीक्षन्निदमब्रवीत्। श्रीभगवानुवाच कथं कश्यपदायादाः पुंश्चल्यां मयि सङ्गताः विश्वासं पण्डिता जातु कामिनीषु न यान्ति हि सालावृकाणां स्त्रीणां च स्वैरिणीनां सुरद्विषः सख्यान्याहुरनित्यानि नूत्नं नूत्नं विचिन्वताम्। श्रीशुक उवाच इति ते क्ष्वेलितैस्तस्या आश्वस्तमनसोऽसुराः जहसुर्भावगम्भीरं ददुश्चामृतभाजनम् ततो गृहीत्वामृतभाजनं हरिर्बभाष ईषत्स्मितशोभया गिरा यद्यभ्युपेतं क्व च साध्वसाधु वा कृतं मया वो विभजे सुधामिमाम् इत्यभिव्याहृतं तस्या आकर्ण्यासुरपुङ्गवाः अप्रमाणविदस्तस्यास्तत्तथेत्यन्वमंसत अथोपोष्यकृतस्नाना हुत्वा च हविषानलम् दत्त्वा गोविप्रभूतेभ्यः कृतस्वस्त्ययनाद्विजैः यथोपजोषं वासांसि परिधायाहतानि ते कुशेषु प्राविशन् सर्वे प्रागग्रेष्वभिभूषिताः प्राम्मुखेषु पविष्टेषु सुरेषु दितिजेषु च धूपामोदितशालायां जुष्टायां माल्यदीपकैः तस्यान्नरेन्द्रकलभोरुलसद्दुकूलः श्रोणीतटालसगतिर्मदविह्वलाक्षी सा कूजती कनकनूपुरसिञ्जितेन कुम्भस्तनी कलशपाणिरथा विवेश तां श्रीमुखीं कनककुण्डलचारुकर्णनासाकपोलवदनां परदेवताख्याम् संवीक्ष्य सम्मुमुहुरुत्स्मितवीक्षणेन देवासुरा विगलितस्तनपट्टिकान्ताम् असुराणां सुधादानं सर्पाणामिव दुर्नयम् मत्वा जातिनुं शसानान्नतान् व्यभजदच्युतः कल्पयित्वा पृथक् पङ्क्तिरुभयेषां जगत्पतिः तांश्चोपवेशयामास स्वासु स्वासु च पङ्क्तिषु दैत्यान् गृहीतकलशो वञ्चयन्नुपसञ्चरैः दूरस्थान् पाययामास जरामृत्युहरां सुधाम् ते पालयन्तः समयमसुराः स्वकृतं नृप तूष्णीमासन् कृतस्नेहा स्त्रीविवादजुगुप्सया तस्यां कृतातिप्रणयाः प्रणयापायकातराः बहुमानेन चाबद्धा नोचुः किञ्चन विप्रियम् देवलिङ्गप्रतिच्छन्नः स्वर्भानुर्देव संसदि प्रविश्य सोममपि बच्चन्द्रार्काभ्यां च सूचितः चक्रेण क्षुरधारेण जहार पिबतः शिरः हरिस्तस्य कबन्धस्तु सुधया प्लावितोपतत् शिरस्त्वमरतान्नीतमजोग्रहमचीकृपत् यस्तु पर्वणि चन्द्रार्कावभिधावति वैरधीः पीतप्राये मृते देवैर्भगवाल्लोकभावनः
पश्यतामसुरेन्द्राणां स्वरूपं जगृहे विभुः। एवं सुरासुरगणाः समदेशकालहेत्वर्थयोगगतयो विफलैर्विकल्पाः तत्रामृतं सुरगणाः फलमञ्जसा पुह्यत्पादपङ्कजरजश्रयणान्न दैत्याः। यद्युद्यतेषु वसुकर्मणो वचोभिर्देवात्मजादिषु नृभिस्तदसत्पुरस्तात् तैरेव सद्भवति यत्क्रियते च तस्मिन् सर्वस्य तद्भवति मूलनिषेचनं यत्। श्रीशुक उवाच इति दानवदैतेया नाविन्दन्नमृतं नृप युक्ताः कर्मणि यत्ताश्च नारायणपराङ्मुखाः साधयित्वामृतं राजन् पाययित्वामृतं सुरान् पश्यतां सर्वभूतानां ययौ गरुडवाहनः सपत्नानां परामृद्धिं दृष्ट्वा च दितिनन्दनाः अमृष्यमाणा उत्पेतुर्देवान् प्रत्युद्यतायुधाः ततः सुरगणाः सर्वे सुधया पीतयैधिताः प्रतिसंयुयुधुः शस्त्रैर्नारायणपरायणाः तत्र देवासुरो नाम रणः परमदारुणः रोधस्युदन्वतो राजन्तुमुलो रोमहर्षणः तत्रान्योन्यं सपत्नास्ते संरब्धमनसो रणे समासाद्यासिभिर्बाणैर्निजघ्नुर्विविधायुधैः शङ्खतूर्यमृदङ्गानां भेरीडमरिणां महान् हस्त्यश्वरथपत्तीनान्नदतान्निस्वनोऽभवत् रथिनो रथिभिस्तत्र पत्तिभिः सह पत्तयः हयाहयैरिभैश्चेभाः समसज्जन्त संयुगे उष्ट्रैः केचिद्विजैः केचिदपरेभिययुः खरैः केचिद्गौरमृगैर्क्षैर्द्वीपिभिर्हरिभिर्भटाः गृध्रैः कङ्कैर्बकैरन्ये श्येनैर्भासैस्तिमिङ्गिलैः शरभैर्महिषैः खड्गैर्गोवृषैर्गवयारुणैः शिवाभिराखुभिः केचित्कृकलासैः शशैर्नरैः बस्तैरेके कृष्णसारैर्हंसैरन्ये च सूकरैः अन्ये जलस्थलखगैः सत्त्वैर्विकृतविग्रहैः सेनयोरुभयोराजन्विविशुस्ते ग्रतोग्रतः चित्रध्वजपटैराजन्नाथपत्रैः सितामलैः महाधनैर्वज्रदण्डैर्विभ्राजद्बार्हचामरैः वातोद्धूतोत्तरोष्णीषैः सत्कृतैर्वर्मभूषणैः स्फुरद्भिर्विशदैः शस्त्रैः सुतरां सूर्यरश्मिभिः देवदानववीराणां ध्वजिन्यौ पाण्डुनन्दना रेजतुर्वीचिमालाभिर्यादसामिव सागरे वैरोचनो बलिः सङ्ख्ये सोऽसुराणां च मूपतिः यानं वैहायसन्नामकामकं मया निर्मितं सर्वसाङ्ग्रामिकोपेतं सर्वाश्चर्यमयं प्रभो अप्रतर्क्यमनिर्देश्यं दृश्यमानमदर्शनम् आस्थितस्तद्विमानाग्र्यं सर्वानीकाधिपैर्वृतः वालव्यजनच्छत्राग्र्यैरेजे चन्द्र इवोदये तस्यासन् सर्वतो यानैर्यूथानां पतयोऽसुराः नमुचिः शम्बरो बाणो विप्रचित्तिरयो मुखः द्विमूर्धा कालनाभोऽथ प्रहेतिर्हेतिरिल्वलः शकुनिर्भूतसन्तापो वज्रदंष्ट्रो विरोचनः हयग्रीवः शङ्कुशिराः कपिलो मेघदुन्दुभिः तारकश्चक्रदृक्शुम्भो निशुम्भो जम्भ उत्कलः अरिष्टोरिष्टनेमिश्च मयश्च त्रिपुराधिपः अन्ये पौलोमकालेया निवातकवचादयः अलब्धभागाः सोमस्य केवलं क्लेशभागिनः सर्व एते रणमुखे बहुशो निर्जितामराः सिंहनादं विमुञ्चन्तः शङ्खान् दध्मुर्महारवान् दृष्ट्वा सपत्नानुत्सिक्तान् बलभित्कुपितो भृशम् ऐरावतन्दिक्करिणमारूढो वियतिस्वराट्
यथा स्रवत्प्रस्रवणमुदयाद्रिमहर्पतिः तस्यासन् सर्वतो देवा नानावाहध्वजायुधाः लोकपालाः सह गणैर्वाय्वग्निवरुणादयः तेऽन्योन्यमभिसंसृत्य क्षिपन्तो नामभिर्मिथः आह्वयन्तो विशन्तोऽग्रे युयुधुर्द्वन्द्वयोधिनः युधे बलिरिन्द्रेण तारकेण दिवस्पतिः वरुणो हेतिना युध्यन्मित्रो राजन्प्रहेतिना यमस्तु कालनाभेन विश्वकर्मामयेन वै शम्बरो युयुधे त्वष्ट्रा सवित्रा तु विरोचनः अपराजितेन नमुचिरश्विनौ वृषपर्वणा सूर्यो बलिसुतैर्देवो बाणज्येष्ठशतेन सह राहुणा च तथा सोमः पुलोम्ना युयुधे निलः निशुम्भशुम्भयोर्देवी भद्रकाली नराशनी वृषा कपिस्तु जम्भेन महिषेण विभावसुः इल्वलः सह वातापिर्ब्रह्मपुत्रैररिन्दमा कामदेवेन दुर्मर्ष उत्कलो मातृभिः सह बृहस्पतिस्तूषणसा नरकेण शनैश्चरः मरुतो निवातकवचैः कालेयैर्वसवो मराः विश्वे देवास्तु पौलोमैरुद्राः क्रोधवशैः सह त एव माजावसुराः सुरेन्द्राद्वन्द्वेन संहत्य च युध्यमानाः अन्योन्यमासाद्य निजघ्नुरोजसा जिगीषवस्तीक्ष्णशरांश्च चिक्षिपुः भूषुण्डिभिश्चक्रगदर्ष्टिपट्टिशैः शक्त्युल्मुखैः प्रासपरश्वधैरपि निस्त्रिंशभल्लैः परिघैः समुद्गरैः सभिण्डिपालैश्च शिरांसि चिच्छिदुः गजास्तुरङ्गाः सरथाः पदातयः सारोहवाः विविधा विखण्डिताः निकृत्तबाहूरुशिरोधराङ्घ्रयश्छिन्नध्वजेष्वासतनुत्रभूषणाः तेषां पदाघातरथाङ्गचूर्णितादायोधनादुल्बण उच्छ्रितस्तदा रेणुर्दिशः खन्द्युमणिं च छादयन्यवर्तता सृक्सृतिभिः परिप्लुतः शिरोभिरुद्धृत्तकिरीटकुण्डलैः संरम्भदृग्भिः परिदष्टदच्छदैः महाभुजैः साभरणैः सहायुधैः सम्प्रास्तृता भूः करभोरुभिर्बभौ कबन्धास्तत्र चोत्पेतुः पतितैः स्वशिरोक्षिभिः उद्यतायुधदोर्दण्डैराधावन्तो भटान्मृधे बलिर्महेन्द्रं दशभिस्त्रिभिरैरावतं शरैः चतुर्भिश्चतुरो वाहानेकेनारोहमार्च्छयत् सतानापततः शक्रस्तावद्भिः शीघ्रविक्रमः चिच्छेदनिशितैर्भल्लैरसम्प्राप्तान् हसन्निव तस्य कर्मोत्तमं वीक्ष्य दुर्मर्षः शक्तिमाददे ताञ्ज्वलन्तीं महोल्काभां हस्तस्थामच्छिनद्धरिः ततः शूलं ततः प्रासं ततस्तोमरमृष्टयः यद्यच्छस्त्रं समादद्यात् सर्वं तदच्छिनद्विभुः ससर्जाथासुरीं मायामन्तर्धानगतोऽसुरः ततः प्रादुरभूच्छैलः सुरानीकोपरि प्रभो ततो निपेतुस्तरवो दह्यमानादवाग्निना शिलाविटङ्कशिखराश्चूर्णयन्तो द्विषद्बलम् महोरगाः समुत्पेतुर्दन्दशूकाः सवृश्चिकाः सिंहव्याघ्रवराहाश्च मर्दयन्तो महासुरान् यातु धान्यश्च शतशः शूलहस्ता विवाससः छिन्धिभिन्धीतिवादिन्यस्तथा रक्षोगणा विभो ततो महाघनाव्योम्निगम्भीरपरुषस्वनाः अङ्गारान्मुमुचुर्वातैराहतास्तनयित्नवः सृष्टो दैत्येन सुमहान् वह्निः श्वसनसारथिः सांवर्तक इवात्युग्रो विबुधध्वजिनीमधाक् ततः समुद्र उद्वेलः सर्वतः प्रत्यदृश्यत प्रचण्डवातैरुद्भूततरङ्गावर्तभीषणः एवं दैत्यैर्महामायैरलक्ष्यगतिभीषणैः
सृज्यमानासु मायासु विषेदुः सुरसैनिकाः न तत्प्रतिविधिं यत्र विदुरिन्द्रादयो नृप ध्यातः प्रादुरभूत्तत्र भगवान् विश्वभावनः ततः सुपर्णां सकृताङ्घ्रिपल्लवः पिशङ्गवासा नवकञ्जलोचनः अदृश्यताष्टायुधबाहुरुल्लसच्छ्रीकौस्तुभानर्घ्यकिरीटकुण्डलः तस्मिन् प्रविष्टे सुरकूटकर्मजा मायाविनेशुर्महतां महीयसी स्वाप्नो यथा हिः प्रतिबोध आगते हरिस्मृतिः सर्वविपद्विनाशिनी दृष्ट्वा मृधे गरुडवाहमथारिवाह आविध्यशूलमहिनोदथ कालनेमिः तल्लीलया गरुडमूर्ध्नि पतद्गृहीत्वा तेनाहनन् नृपसवाहमरिन्त्रधीशः माली सुमाल्यति बलौ युधिपेततुर्यच्चक्रेण कृत्तशिरसावथ माल्यवांस्तम् आहत्य तिग्मगदया हनदण्डजेन्द्रं तावच्छिरोच्छिनदरेर्नदतोरिणाद्यः श्रीशुक उवाच थोऽसुराः प्रत्युपलब्धचेतसः परस्य पुंसः परयानुकम्पया जघ्नुर्भृशं शक्रसमीरणादयस्तां रणेयैरभिसंहताः पुरा वैरोचनाय संरब्धो भगवान् पाकशासनः उदयच्छद्यदा वज्रं प्रजाहाहेति चुक्रुषुः वज्रपाणिस्तमाहेदन् तिरस्कृत्य पुरस्थितम् मनस्विनं सुसम्पन्नं विचरन्तं महामृधे इन्द्र उवाच नटवन्मूढमायाभिर्मायेषान्नो जिगीषसि जित्वा बालान् निबद्धाक्षान् यथा हरति तद्धनम् आरुरुक्षन्ति मायाभिरुत्सिसृप्सन्ति ये दिवम् तान् दस्यून् विधुनोम्यज्ञान् पूर्वस्माच्च पदादधः सोऽहं दुर्मायिनस्तेऽद्य वज्रेण शतपर्वणा शिरो हरिष्ये मन्दात्मन् घटस्वज्ञातिभिः सह बलिरुवाच सङ्ग्रामे वर्तमानानां कालेनोदितकर्मणाम् कीर्तिर्जयो जयो मृत्युः सर्वेषां स्युरनुक्रमात् तमिमं कालरशनं जनाः पश्यन्ति सूरयः न हृष्यन्ति न शोचन्ति तत्र यूयमपण्डिताः न वयं मन्यमानानामात्मानं तत्र कारणम् गिरो वः साधुशोच्यानां गृह्णीमो मर्मताडनाः श्रीशुक उवाच प्रत्याक्षिप्य विभुं वीरो नाराचैर्वीरमर्दनः आकर्णपूर्णैरहनदाक्षेपैराहतं पुनः एवन्निराकृतो देवो वैरिणा तथ्यवादिना नामृष्यत्तदधिक्षेपन्तोत्राहत इव द्विपः प्राहरत्कुलिशं तस्मा अमोघं परमर्दनम् स यानोऽन्यपतद्भूमौ छिन्नपक्ष इवाचलः सखायं पतितं दृष्ट्वा जम्भो बलिसखः सुहृत् अभ्ययात् सौहृदं सख्युर्हतस्यापि समाचरन् ससिंहवाह आसाद्य गदामुद्यम्य रंहसा जत्रावताडयच्छक्रं गजं च सुमहाबलः गदाप्रहारव्यथितो भृशं विह्वलितो गजः जानुभ्यां धरणीं स्पृष्ट्वा कश्मलं परमं ययौ ततो रथो मातलिना हरिभिर्दशशतैर्वृतः आनीतो द्विपमुत्सृज्य रथमारुरुहे विभुः तस्य तत्पूजयन् कर्मयन्तुर्दानवसत्तमः शूलेन ज्वलता तन्तुस्मयमानो हनन्मृधे सेहेरुजं सुदुर्मर्षं सत्त्वमालम्ब्यमातलिः इन्द्रो जम्भस्य संक्रुद्धो वज्रेणापाहरच्छिरः जम्भं श्रुत्वा हतन्तस्य ज्ञातयो नारदादृशेः नमुचिश्च बलः पाकस्त्रयोपेयुस्त्वरान्विताः वचोभिः परुषैरिन्द्रं मर्दयन्तोऽस्य मर्मसु शरैरवाकिरन्मेघाधाराभिरिव पर्वतम्
हरीन् दशशतानाजौ हर्यश्वस्य बलः शरैः तावद्भिरर्दयामास युगपल्लघुहस्तवान् शताभ्यां मातलिं पाको रथं सावयवं पृथक् सकृत्सन्धानमोक्षेण तदद्भुतमभूद्रणे नमुचिः 15 स्वर्णपुङ्खैर्महेषुभिः आहत्य व्यनदत्सङ्ख्ये सतो य इवतो यदः सर्वतः शरकूटेन शक्रं सरथसारथिम् छादयामासुरसुराः प्रावृट्सूर्यमिवाम्बुदाः अलक्षयन्तस्तमतीव विह्वला विचुक्रुषुर्देवगणाः सहानुगाः अनायकाः शत्रुबलेन निर्जिता वणिक्पथा भिन्ननवो यथार्णवे ततस्तुराषाढिषु बद्धपञ्जराद्विनिर्गतः साश्वरथध्वजाग्रणीः बभौ दिशः खं पृथिवीं च रोचयन् स्वतेजसा सूर्य इव क्षपात्यये निरीक्ष्य पृतनान् देवः परैरभ्यर्दितां रणे उदयच्छद्रिपून् हन्तुं वज्रं वज्रधरोरुषा स तेनैवाष्टधारेण शिरसि बलपाकयोः ज्ञातीनां पश्यतां राजन् जहार जनयन् भयम् नमुचिस्तद्वधन् दृष्ट्वा शोकामर्षरुषान्वितः जिघांसुरिन्द्रं नृपते चकार परमोद्यमम् अश्मसारमयं शूलं घण्टावद्धेमभूषणम् प्रगृह्याभ्यद्रवत्क्रुद्धो नमुचिर्दानवोत्तमः तदा विद्यमहावीर्यो हतोऽसीति वितर्जयन् प्राहिणोद्देवराजाय निनदन् मृगराडिव तदा पतद्गगनतले महाजवन्निचिच्छिदे हरिरिषुभिः सहस्रधा तमाहनन् नृपकुलिशेन कन्धरे रुषान्वितस्त्रिदशपतिः शिरोहरन् ततोऽस्य न त्वचमपि वज्र ऊर्जितो बिभेदयः सुरपतिनौजसेरितः तदद्भुतं परमतिवीर्यवृत्रभित्तिरस्कृतो नमुचिशिरोधरत्वचा तस्मादिन्द्रो बिभेच्छत्रोर्वज्रः प्रतिहतो यतः किमिदं दैवयोगेन भूतं लोकविमोहनम् येन मे पूर्वमद्रीणां पक्षच्छेदः प्रजात्यये कृतो निविशतां भारैः पतत्रैः पततां भुवि तपःसारमयं त्वाष्ट्रं वृत्रो येन विपाटितः अन्ये चातिबलोपेताः सर्वास्त्रैरक्षतत्वचः सोऽयं प्रतिहतो वज्रो मया मुक्तोऽसुरेल्पके नाहं तदा ददे वज्रं ब्रह्मतेजोऽप्यकारणम् इति शक्रं विषीदन्तमाहवागशरीरिणी नायं शुष्कैरथो नार्द्रैर्वधमर्हति दानवः मयास्मै यद्वरो दत्तो मृत्युर्नैवार्द्रशुष्कयोः अतोऽन्यश्चिन्तनीयस्ते उपायो मघवन्नृपोः तान् दैवीं गिरमाकर्ण्यमघवान् सुसमाहितः ध्यायन्फेनमथा पश्यदुपायमुभयात्मकम् न शुष्केण न चार्द्रेण जहार नमुचेः शिरः तन्तुष्टुवुर्मुनिगणा माल्यैश्चावाकिरन् विभुम् गन्धर्वमुख्यौ जगतुर्विश्वावसुपरावसु देवदुन्दुभयो नेदुर्नर्तक्यो नन्दृतुर्मुदा अन्येऽप्येवं प्रतिद्वन्द्वान् वाय्वग्निवरुणादयः सूदयामासुरस्त्रौघैर्मृगान् केसरिणो यथा ब्रह्मणा प्रेषितो देवान् देवर्षिर्नारदो नृप वारयामास विबुधान् दृष्ट्वा दानवसंक्षयम् नारद उवाच भवद्भिरमृतं प्राप्तन्नारायणभुजाश्रयैः श्रिया समेधिताः सर्वे उपारमत विग्रहात् श्रीशुक उवाच संयम्यमन्युसंरम्भं मानयन्तो मुनेर्वचः सङ्गीयमानानुचरैर्ययुः सर्वे त्रिविष्टपम् ये वशिष्टारणे तस्मिन्नारदानुमतेन ते बलिं विपन्नमादाय अस्तङ्गिरिमुपागमन्
तत्राविनष्टावयवान् विद्यमानशिरोधरान् उशना जीवयामास सञ्जीविन्या स्वविद्यया बलिश्चोशनसा स्पृष्टः प्रत्यापन्नेन्द्रियस्मृतिः पराजितोऽपि नाखिद्यल्लोकतत्त्वविचक्षणः। श्रीशुक उवाच वृषध्वजो निशम्येदं योषिद्रूपेण दानवान् मोहयित्वा सुरगणान् हरिः सोममपाययत् वृषमारुह्य गिरिशः सर्वभूतगणैर्वृतः सह देव्या ययौ द्रष्टुं यत्रास्ते मधुसूदनः सभाजितो भगवता सादरं सोमया भवः सूपविष्ट उवाचेदं प्रतिपूज्य स्मयन् हरिम् देवदेव जगद्व्यापिन् जगदीश जगन्मय सर्वेषामेव भावानां त्वमात्मा हेतुरीश्वरः तवैव चरणाम्भोजं श्रेयस्कामानिराशिषः विसृज्यो भयतः सङ्गं मुनयः समुपासते त्वं ब्रह्मपूर्णममृतं विगुणं विशोकमानन्दमात्रमविकारमनन्यदन्यत् विश्वस्य हेतुरुदयस्थितिसंयमानामात्मेश्वरश्च तदुपेक्षतया नपेक्षः एकस्त्वमेव सदसद्वयमद्वयं च स्वर्णं कृताकृतमिवेह न वस्तुभेदः अज्ञानतस्त्वयि जनैर्विहतो विकल्पो यस्माद्गुणव्यतिकरो निरुपाधिकश्च त्वां ब्रह्म केचिदवयन्त्युत धर्ममेक एके परं सदसतोः पुरुषं परेशम् अन्ये वदन्ति नवशक्तियुतं परं त्वां केचिन्महापुरुषमव्ययमात्मतन्त्रम् नाहं परायुरुषयो न मरीचिमुख्या जानन्ति यद्विरचितं खलु सत्त्वसर्गाः यन्मायया मुषितचेतस ईशदैत्यमर्त्यादयः किमुत शश्वतभद्रवृत्ताः सत्वं समीहसि ततस्थितिजन्मनाशान् भूते हितं च जगतो ह्यपि बन्धमोक्षौ वायुर्यथा विशति खञ्च चराचराख्यं सर्वं त्वदात्मकतया वगमोऽनुतिस्ते अवतारा मया दृष्टा रममाणस्य ते गुणैः सोऽहं तद्द्रष्टुमिच्छामि यत्ते योषिद्वपुर्धृतम् येन सम्मोहिता दैत्याः पायिताश्चामृतं सुराः तद्दिदृक्षव आयाताः परं कौतूहलं हिनः। श्रीशुक उवाच एवमभ्यर्थितो विष्णुर्भगवान् शूलपाणिना प्रहस्य भावगम्भीरं गिरिशं प्रत्यभाषत। श्रीभगवानुवाच कौतूहलाय दैत्यानां योषिद्वेषो मया कृतः पश्यतासुरकार्याणि गते पीयूषभाजने तत्तेऽहं दर्शयिष्यामि दिदृक्षोः सुरसत्तमा तत्कामिनां च मन्तव्यं सङ्कल्पप्रभवोदयम्। श्रीशुक उवाच इति ब्रुवाणो भगवांस्तत्रैवान्तरधीयत सर्वतश्चारयंश्चक्षुर्भव आस्तसहो मया ततो ददर्शोपवने वरस्त्रियं विचित्रपुष्पारुणपल्लवद्रुमे विक्रीडतीं कन्दुकलीलयालसन्नितम्बपर्यस्तदुकूलमेखलाम् आवर्तनोद्वर्तनकम्पितस्तनप्रकृष्टहारोरुभरैः पदे पदे प्रभज्यमानामिव मध्यतश्चलत्पदप्रवालन्नयतीं ततस्ततः दिक्षु भ्रमत्कन्दुकचापलैर्भृशं प्रोद्विग्नतारायतलोललोचनाम् स्वकर्णविभ्राजितलोलकुण्डलोल्लसत्कपोलालकमण्डिताननाम् श्लथद्दुकूलाङ्कबरीं च विच्युतां सन्नह्यतीं वामकरेण वल्गुना विनिघ्नतीमन्यकरेण कन्दुकं विमोहयन्तीं जगदात्ममायया तां वीक्ष्य देव इति कन्दुकलीलयेषद्व्रीडास्फुटस्मितविसृष्टकटाक्षमूढः स्त्रीप्रेक्षणप्रतिसमीक्षणनिरवृतात्मानात्मानमन्तिक उमां स्वगणाश्च वेद तस्याः कराग्रात् स तु कन्दुको यदा गतो विदूरन्तमनुव्रजन्त्याः
वासः सूत्रं लघुमारुतो हरद्भवस्य देवस्य किलानुपश्यतः एवं तां रुचिरापाङ्गीं दर्शनीयां मनोरमां दृष्ट्वा तस्यां मनश्चक्रे विलज्जन्त्यां भवः किल तयापहृतविज्ञानस्तत्कृतस्मरविह्वलः भवान्या अपि पश्यन्त्या गतह्रीस्तत्पदं ययौ सा तमायान्तमालोक्य विवस्त्रा व्रीडिता भृशम् निलीयमाना वृक्षेषु हसन्ती नान्वतिष्ठत तामन्वगच्छद्भगवान् भवः प्रव्यथितेन्द्रियः कामस्य च वशन्नीतः करेणुमिव यूथपः सोऽनुव्रज्यातिवेगेन गृहीत्वा निच्छतीं स्त्रियम् केशबन्ध उपानीय बाहुभ्यां परिषस्वजे सोपगूढा भगवता करिणा करिणी यथा इतस्ततः प्रसर्पन्ती विप्रकीर्णशिरोरुहा आत्मानं मोचयित्वाङ्गसुरर्षभभुजान्तरात् प्राद्रवत्सा पृथुश्रोणी माया देवविनिर्मिता तस्यासौ पदवीं रुद्रो विष्णोरद्भुतकर्मणः प्रत्यपद्यत कामेन वैरिणेव विनिर्जितः तस्यानुधावतो रेतश्च स्कन्दामोघरेतसः शुष्मिणो यूथपस्येव वासितामनुधावतः यत्र यत्रापतन्मह्यां रेतस्तस्य महात्मनः तानि रुद्रस्य हेम्नश्च क्षेत्राण्यासन्महीपते सरित्सरस्सु शैलेषु वनेषूपवनेषु च यत्र क्वचासन् ऋषयस्तत्र सन्निहितो हरः स्कन्ने रेतसि सोपश्यदात्मानं देवमायया जडीकृतं नृपश्रेष्ठसन्न्यवर्तत कश्मलात् अथावगतमाहात्म्य आत्मनो जगदात्मनः अपरिज्ञेयवीर्यस्य न मेने तदुदाहृतम् तमविक्लवमव्रीडमालक्ष्य मधुसूदनः उवाच परमप्रीतो बिभ्रत्स्वां पौरुषीं तनुम् श्रीभगवानुवाच दिष्ट्या त्वं विबुधश्रेष्ठस्वान्निष्ठामात्मना स्थितः यतो दुस्तरया स्वैरं मोहितोऽस्यङ्गमायया को नु मेतितरेन्मायां विषक्तस्त्वदृते पुमान् तांस्तान् विसृजतीं भावान् दुस्तरामकृतात्मभिः सेयं गुणमयी माया न त्वामभिभविष्यति मया समेतं कालेन कामरूपेण भागशः श्रीशुक उवाच एवं भगवता राजन् श्रीवत्साङ्केन सत्कृतः आमन्त्यतं परिक्रम्य सगणस्वालयं ययौ आत्मांशभूतान् तां मायां भवानीं भगवान् भवः शंसतां ऋषिमुख्यानां प्रीत्या तुष्टाव भारत अयि व्यपश्यस्त्वमुजस्य मायां परस्य पुंसः परदेवतायाः अहङ्कलानां वृषभो विमुह्ये यया वशोऽन्ये किमुता स्वतन्त्राः यं मामपृच्छस्त्वमुपेत्य योगात् समासहस्रान्त उपारतं वै स एष साक्षात् पुरुषः पुराणो न यत्र कालो विशते न वेदः श्रीशुक उवाच इति ते भिहितस्तात विक्रमः शार्गधन्वनः सिन्धोर्निर्मथने येन धृतः पृष्ठे महाचलः एतन्मुहुः कीर्तयतोऽनुशृण्वतो नरिष्यते जातु समुद्यमः क्वचित् यदुत्तमश्लोकगुणानुवर्णनं समस्तसंसारपरिश्रमापहम् असदविषयमङ्घ्रिं भावगम्यं प्रपन्नानमृतममरवर्यानाशयत्सिन्धुमथ्यम् कपटयुवतिवेषो मोहयन् यः सुरारींस्तमिमुपसृतानां कामपूरन्नतोऽस्मि।